एकादशमुख हनुमत्कवचम्। श्रीगणेशाय नमः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहच्चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवता परिकीर्तिता। छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। छं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात्। क्रमादेकादशादेव मावर्तनजपासुधीः। वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तु
तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामाति मुदा स्वभर्तुः पादौ ननामाति मुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहच्चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः छं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः यं यं चिन्तयते चार्थं
तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवता परिकीर्तिता। छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। छं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात्।
क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहच्चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः छं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 सहस्राणि
पठेत् शुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहत् चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवता परिकीर्तिता छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः छं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं
स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। 2 वारं वा 3 वारं वा पठन्नायुष्यमापुनुयात्। क्रमादेकादशादेव मा वर्तन जपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य 11 मुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। छं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा 11 मुखस्यैतद्
गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् 2 वारं वा 3 वारं वा पठन्नायुष्यमापुनुयात् क्रमादेकादशादेव मा वर्तन जपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामाति मुदा स्वभर्तुः पादौ ननामाति मुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य 11 मुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहत् चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्य 11 वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवता परिकीर्तिता छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः छं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा
रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात्। क्रमादेकादशादेव मा वर्तनजपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। छं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः
कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्य मैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहत् चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दनऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवता परिकीर्तिता छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः छं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु
नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात् क्रमादेकादशादेव मा वर्तनजपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहच्चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवता परिकीर्तिता छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः छं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः
आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात्। क्रमादेकादशादेव मावर्तनजपासुधीः। वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुराननभासितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादश वक्त्रस्य धीमतः हनुमत् स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवता परिकीर्तिता। छन्दोनुष्टुपसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। छं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नाशां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाक्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसौं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु
चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मामेज्ञेयां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 सहस्राणि पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमापुनुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षान् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः पादौ ननामातिमुदा स्वभर्तुः। अगस्त्यसार संहितायाम 11 मुख हनुमत कवचम संपूर्णम। अगस्त्य संहिता में कहा गया अगस्त्य ऋषि के द्वारा यह हनुमान जी का 11 मुखी कवच बहुत ही प्रभावशाली स्तोत्र है। इसका पाठ श्रवण करने से सभी संकट दूर हो जाते हैं। आप पाठ अवश्य श्रवण करें और इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री राम।